श्रीवैष्णवेभ्यः नानागोत्रेभ्यः नानानामेभ्यः स्वासुदेव्याः मन्त्रजपदक्षिणयजमानस्य मनसोत्साह परिमितहिरण्यं तुभ्यमहं सम्प्रददे पुण्याः वासनजलेन सर्वसंभारादीञ्च सम्प्रोक्ष्य ओम येन देवाः पवित्रेण आत्मानं वृधे सदा तेन सहस्रधारेण सुदोद्यामगो हिरण्मयो तेन ब्रह्मविदो भयो भूतं ब्रह्म पुनेमहे इन्द्रस्सुनीते सह मा पुनातु सोमस्वस्या वर्णः समेक्षा यमो राजा मूर्धयन्त्या पुनातु प्राणायाम्या अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य यादाध्रनादस्य पंचात्मकस्वरूपस्य यादरुषितभोपरक्षेत्रस्य भक्तजनहृदयस्य त्राणपरायणस्य अखण्ड भारतावनि पुनर्व्यवस्थीकरण सुस्थिर सुपरिपालन अनुग्रह कृपा कटाक्षफलसिद्ध्यर्थं यादाद्रिक्षेत्रे नवान्निक एकगुण्डात्मक वार्षिक ब्रह्मोत्सव अंगत्वेन रक्षाबंधन कौतुक धारण आराधनाख्यं कर्म करिष्ये इति संकल्प्य ओम रक्षासूत्रादिकं पंचोपनिषन्मन्त्रै प्रोक्ष्य ओम ज्ञानप्राय परमेशात्मने नमः ओम ज्ञानप्राय पुरुषात्मने नमः ओम रामनप्राय विश्वात्मने नमः ओम भावनप्राय निवृत्त्यात्मने नमः ओम लामनप्राय सर्वात्मने नमः श्रीमन्त्रेण श्रियमावाह्य ओम श्रीं श्रियै नमः आगच्छागच्छेत्यावाह्य फड सुदर्शन गायत्र्या रक्षादेवतायै नमः प्रणामा स्वागता प्रतिमा स्थापना भूमिकीकरण मुद्रां प्रदर्श्य श्रामिति षडङ्गन्यासं कृत्वा ओम श्रामहृयाय नमः श्री स्वाहा श्रोषिखाय वरस्यै गोदाय श्रवणेत्राभ्यां औषधे सहस्राय फड पद्मनेत्रां प्रदर्श्य आवाहयदेवतां समर्पयामि पादयोपाद्यं समर्पयामि आचमनीयं समर्पयामि औपचारिकेन स्नानं समर्पयामि स्नानानन्तरं भागधेयेनैवैनं प्रणयति ब्राह्मणार्षगोद्धरेद ब्राह्मणोमेन देवताभिरुद्धरले यावदेव वै देवतास्ताः सर्वा वै ब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कृत्य पर्याप्त्यानन्तरायाय सर्वस्तवादिरात्रमुत्तममहद्भवति सर्वस्याप्यै सर्वस्य सर्वमेव भवति सर्वं जय ऐश्वर्यं भवति शतमिनिशतन्दीर्घमायु अग्नेरस्वयदेवोर्भयेन्द्रावदेवोर्देविहावः अयमोर्धारयेशेवर्चासमानातमशो अशो पश्यति पुत्रं पश्यति पौत्रं प्रप्रजया पदुर्लघुनेत्रायते यस्यैवमिदिशो विहोरन्ति योगेन एवं वेद श्रेष्ठानि द्रव्याणि द्रव्याणि धेहित्यं चित्तं दक्षस्य सुभगत्वमस्मि सुभगत्वमिति सुभगत्वम् अस्मीत्यस्मि अरिष्टं तनूनां स्वात्मानं वाजसूर्यत्वं
सुधिरत्वमन्धात् सुधिरत्वमिति सुधिनात्वम् महते महते सौभागाय सौभागाय सत्यं सत्यं तेषाभ्याम् तेषाभ्याम् महिमानम् महिमानाम् इन्द्रियम् इन्द्रियमिति इन्द्रियम् अस्मान्सु स्विन्द्रावरुण इन्द्रावरुणा घृतश्च्युतः घृतश्च्युतस्त्रिभिः घृतश्च्युतरिते घृतश्च्युतः स्त्रिभिः स्वात्तेभिः त्रिभिरिति त्रिभिः स्वात्तेभिरवतम् अवतम् शुभः सुभत्पति पति इति पति एष विस्तवितु विस्तवित् पवते पवते मनीषी मनीषी सोमाः सोमो विश्वस्य विश्वस्य भुवानस्य भुवानस्य राजा राजेति राजा द्रप्साङ्गे ये रजन् विदधेषु विदधेष्विन्दोः इन्दुर्वि विवारम् वारमव्यम् अव्यम् समया समयाति अतियाति यातीति याति ओम स्वस्ति विनय ओम अनाधृष्टा वरस्तादग्नेराधे बच्च आयुर्मेदाः पुत्रवादे दक्षिणदगिन्द्रस्याधे पत्ये प्रजामेदाः सुषदा पश्चाद्देवस्यास विदुराधे पत्ये चक्षुरमेधा आश्रोतिरुत्तरतो धातुराधे पत्ये राजस्पोषं मेदाः विधृतिरुपरिष्टात्र हस्पदेराधे पत्योजो मेधा विश्वाभ्यमानाष्ट्राभ्यस्पाहे मनोरश्वासे कश्यपस्य त्रिगायुषम् जपदग्ने स्त्रिगायुषम् यद्देवानान्त्रिगायुषम् तन्मे अस्तु त्रिगायुषम् येन धाता बृहस्पतिरिन्द्रस्य जायुषे पावतु तेन देववामि ब्रह्मणा जीवाता वे जीवानाय दीर्घायुत्वाय बलाय वर्चासे सुप्रजास्त्वाय जासा अथो जीव शरदः शतम् ओम भवजत भानाज संजोः अग्निस्त्रेणित्रिधातोऽन्याक्षेदुविदथा कपिः सत्रे घोरे गादशागो इह यक्षच्च विप्रजच्छदा विप्रोधोतः परिष्कृतः नभन्धा बन्धके सभे इन्द्राविष्टो दृगम्भिताश्चम्बरस्थलवपुरो नवदिन्दष्टधिष्ठल् शतं वर्षदः सहस्रं जजागतो अथो प्रत्युदरस्य वीरान् उत भाताभिः च मन्वभेरदभेत्वा जहति पुत्रदेवाः अथा ब्रवीत् पुत्रमिन्द्रो हरिश्चल् सखे विष्णो वितरं विक्रमस्व रोचनो रोचभानः शोभनः शोभमानः कल्याणः प्रतिभागनादे दिमः प्राते भगवान्नाद हिम धीमाः ओ श्रिये आयुर्विश्वं विश्वमायुरसे महि प्राजान्दाशाराधीनिधे यस्मै शातञ्जीवे मदातो वयन्ते चक्रदत्स्वपाय भूवदग्ने व्याजस्वरो दासे उरुचे युञ्जन्तु भरत विश्ववेदसामन्नाय नवासारातहौयम् दूरे चित्सन्तामरुषास इन्द्रमाच्या वयन्तु सख्याय विप्रम् यद्गायत्रीम् बृहते मर्कमस्मै सौत्रामन्यादधूषन्त देवाः अद्भुत्वा राजा वरुणाह्वयतु सोमस्त्वाह्वयतु पर्वतेभ्यः इन्द्रस्त्वाह्वयतु विद्भ्याभ्यः शेन भूत्वा विशापातेमाः शेन हव्यन्नायत्वा परस्मादन्यक्षेत्रे अपारध्वम् चरन्तम् अश्विना पन्था गृणताम् सुगन्धा इमम् सा जाताभिसंवेशध्वम् ह्वयन्तु त्वा प्रतिजना प्रतिमित्रा वृषता
ఇంద్రాగ్ని విశ్వే దేవాస్తే విషక్షేమామదేధరన్ యస్తే హవం వివదత్స జాతో యశ్చ నిష్ట్యాః అపాంచమింద్రతం కృత్వా క్షేమమిహ వాగమయా ஆனுளையான் அகதே கொண்டு வந்து தானே இன்னருள் செய்து என்னை முத்தவம் தானானான் மீனாய் ஆமையுமாய் நரசிங்கமாய் குரலாய் தானார் ஏனமுமாய் கற்கியாம் இன்னும் கார்வண்ணனே ஓம் పురుషేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి ఆవహంతే వితన్వానా వాసాగం శివభగవానశ్చ అన్నపానే చ సర్వదా తతో మే శ్రీరామః లోమశాం బలుభిః సహ స్వాహా ఆమాయందు బ్రహ్మచారిణ స్వాహా శతమానం భవతి సదాయ పురుషేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి తథాస్తు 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 శీఘ్రమేవ పునర్దర్శన సుమంగళి ప్రాప్తిరస్తు శుభం ఆశిషస్సందు యజమానస్య మాః రోచమాన శోభన శోభమాన కళ్యాణ మీకే కాదు ఇదంతే దక్షిణతో వృషభే ద్రవ్యః ఇంద్రోదయాతి నపరాజయాతి రాజో రాజ సురాజయాతి శ్రీయాదాది లక్ష్మీనాథమస్తం సంపూర్ణ అనుగ్రహ సాక్ష సిద్ధిరస్తు అని నాకు రెండు ఇచ్చారు. ఇదంతే దక్షిణతో వృషభే ద్రవ్యః ఇంద్రోదయాతి నపరాజయాతి రాజో రాజ సురాజయాతి శుభం కథన Don't ever talk like this. ధైర్యం ముందు రైట్ ముందుకు రాక ఇప్పుడు మమ్మల్ని ట్రైన్ అయ్యారు.